ॐ भगवान् पीता रात्रिः शरदो फुल्लमल्लिका वीक्षरन्तं मनश्चक्रे योगमायामुपाश्रिताः तदोडुराजः ककुवः करैर्मुखम् प्राच्या विलिम्पन्नरुणेन शन्तमैः साचर्षणीनामुदगाशुचो मृजन् प्रियः प्रियायायव दीर्घदर्शनाः दृष्ट्वा कुमुदवन्तमखण्डमण्डलम् रमाननाहं नवकुङ्कुमारुणम् वनं च तत्कोमलगोभिरञ्जितं जगौ कलं वामदृशा मनोहरम् निशम्य गीतं तदनङ्गवर्धनं व्रजस्त्रियः कृष्णगृहीतमानसः आजग्मुरन्योन्यमलक्षितोद्यमाः स यत्र कान्तो जवलोलकुण्डलः सा निशम्य गीतं तदनङ्गवर्धनं व्रजस्त्रियः कृष्णगृहीतमानसा आजग्मुरन्योन्यमलक्षितोद्यमः स यत्र कान्तो जवलोलकुण्डलः ॐ स्वागतं वो महाभागः प्रियं किं करवाणि वः व्रजस्यानामयं काचित् ब्रूतागमनकारणम् रजन्येषा घोररूपा घोरसत्त्वनिषेविता प्रतियाता व्रजं नेह स्थेयं स्त्रीभिः सुमध्यमा श्रीकृष्ण गोविन्द